शिवाय। स्थिरस्थाणुः प्रभुर्भीमः प्रवरो वरदो वरः। सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः। जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः। हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभुः। प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः। श्मशानवासी भगवान् खचरो गोचरोर्दनः। अभिवाद्यो महाकर्मा तपस्वी भूतभावनः। उन्मत्तवेषप्रच्छन्नः सर्वलोकप्रजापतिः। महारूपो महाकायो वृषरूपो महायशाः। महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः। लोकपालोऽन्तर्हितात्मा प्रसादो हयगर्दभिः। पवित्रं च महांश्चैव नियमो नियमाश्रितः। सर्वकर्मा स्वयंभूतः आदिरादिकरो निधिः। सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः। चन्द्रः सूर्यः शनिः केतुः ग्रहो ग्रहपतिर्वरः। अत्रिरत्र्या नमस्कर्ता मृगबाणार्पणो नघः। महातपा घोरतपा अदीनो दीनसाधकः। संवत्सरकरो मन्त्रः प्रमाणं परमं तपः। योगी योज्यो महाबीजो महारेता महाबलः। सुवर्णरेताः सर्वज्ञः सुबीजो बीजवाहनः। दशबाहुस्त्वनिमिषो नीलकण्ठउमापतिः। विश्वरूपस्वयं श्रेष्ठो बलवीरो बलो गणः। गणकर्ता गणपतिः दिग्वासाः काम एव च। मन्त्रवित् परमो मन्त्रः सर्वभावकरो हरः। कमण्डलुधरो धन्वी बाणहस्तः कपालवान्। अशनी शतघी खड्गी पट्टिशी चायुधी महान्। स्रुवहस्तः सुरूपश्च तेजस्तेजस्करो निधिः। उष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तथा। दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च। शृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः। अजश्च बहुरूपश्च गन्धधारी कपर्द्यपि। ऊर्ध्वरेता ऊर्ध्वलिङ्गः ऊर्ध्वशायी नभस्थलः। त्रिजटी चीरवासाश्च रुद्रः सेनापतिर्विभुः। अहश्चरो नक्तञ्चरः तिग्ममन्युः सुवर्चसः। गजः दैत्यः कालो लोकधाता गुणाकरः। सिंहशार्दूलरूपश्च आर्द्रचर्माम्बरावृतः। कालयोगी महानादः सर्वकामचतुष्पथः। निशाचरः प्रेतचारी भूतचारी महेश्वरः। बहुभूतो बहुधरः स्वर्भानुरमितो गतिः। नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः। घोरो महातपाः पाशो नित्यो गिरिरुहो नभः। सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रितः। अधर्षणो दर्शनात्मा यज्ञः कामनाशकः। दक्षयागापहारी च सुसहो मध्यमस्तथा। तेजोपहारी बलः मुदितोऽर्थो जितो वरः। गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः। न्यग्रोधरूपो न्यग्रोधो वृक्षकर्णस्थितिर्विभुः। सुतीक्ष्णदशनश्चैव महाकायो महाननः। विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः। तीक्ष्णतापश्च हर्यश्वः सहायः कर्मकालवित्। विष्णुप्रसादितो यज्ञः समुद्रो बडवामुखः। हुताशनसहायश्च प्रशान्तात्मा हुताशनः। उग्रतेजा महातेजा जन्यो विजयकालवित्। ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च। शिखी मुण्डी जटी ज्वाली मूर्तिजो मूर्धगो बली। वेणवी पणवी ताली खली कालकटङ्कटः। नक्षत्रविग्रहमतिः गुणबुद्धिर्लयोगमः। प्रजापतिः विश्वबाहुः विभागः सर्वगोमुखः। विमोचनः सुसरणो हिरण्यकवचोद्भवः। मेघजो बलचारी च महीचारी स्तुतस्तथा। सर्वतूर्यनिनादी च सर्वतोद्यपरिग्रहः। व्यालरूपो गुहावासी गुहो माली तरङ्गवित्। त्रिदशः कालधृक्कर्म सर्वबन्धविमोचनः। बन्धनस्त्वसुरेन्द्राणां युधि शत्रुविनाशनः। साङ्ख्यप्रसादो दुर्वासाः सर्वसाधुनिषेवितः। प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवित्। सर्ववासः सर्वचारी दुर्वासा वासवो मरः। हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः। लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः। संग्रहो निग्रहः कर्ता सर्पचीरनिवासनः। मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः। सर्वकालप्रसादश्च सुबलो बलरूपधृत्। सर्वकामप्रदश्चैव सर्वदः सर्वतोमुखः। आकाशनिर्विरूपश्च निपाति ह्यवशः खगः। रौद्ररूपोऽंशुरादित्यो बहुरश्मिः सुवर्चसी। वसुवेगो महावेगो मनोवेगो निशाचरः। सर्ववासी श्रियावासी उपदेशकरो करः। मुनिरात्मनिरालोकः सम्भग्नश्च सहस्रदः। पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः। उन्मादो मदनः कामो ह्यश्वत्थोऽर्थ करो यशः। वामदेवश्च वामश्च प्राग्दक्षिण उदङ्मुखः। सिद्धयोगी महर्षिश्च सिद्धार्थः सिद्धसाधकः। भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाखश्च षष्टिभागो गवां पतिः। वज्रहस्तश्च विष्कम्भी चमूस्तम्भन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः। वाचस्पत्यो वाजसनो नित्यमाश्रितपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित्। ईशान ईश्वरः कालो निशाचारी पिनाकभृत् निमित्तस्थो निमित्तं च नन्दिर्नन्दीकरो हरिः। नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः। चतुर्मुखो महालिङ्गः चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः। बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः इतिहासः सकल्पश्च गौतमोऽथ निशाकरः। दम्भो ह्यदम्भो वैदम्भो वश्यो वशकरः कलिः लोककर्ता पशुपतिः महाकर्ता ह्यनौषधः। अक्षरं परमं ब्रह्म बलवत् शक्र एव च नित्यो ह्यनित्यो शुद्धात्मा शुद्धो मान्यो गतागतः। बहुप्रसादः सुस्वप्नो दर्पणोऽथ त्वमित्रजित् वेदकारो मन्त्रकारो विद्वान् समरमर्दनः। महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः। वृषभः शङ्करो नित्यवर्चस्वी धूमकेतनः नीलस्तधङ्गलुब्धश्च शोभनो निरवग्रहः। स्वस्तिदः स्वस्तिभावश्च भागी भागकरो लघुः। उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां। महापादो महाहस्तो महाकायो महायशाः महामूर्धा महामात्रो महानेत्रो निशालयः। महान्तको महाकर्णो महाक्षश्च महाहनुः महानासो महाकम्बुः महाग्रीवश्मशानभाक्। महावक्षा महोरस्को ह्यन्तरात्मा मृगालयः लम्बनो लम्बितोष्ठश्च महामायः पयोनिधिः। महादन्तो महादंष्ट्रो महाजिह्वो महामुखः। महानखो महारोमा महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः। स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुः अनलो वायुवाहनः। गण्डली मेरुधामा च देवाधिपतिरेव च अधर्वशीर्षः सामास्यः ऋक्सहस्रामिते क्षणः। यजुः पादभुजो गुह्यः प्रकाशो जङ्गमस्तथा। अमोघार्थः प्रसादश्च अभिगम्यः सुदर्शनः। उपकारः प्रियः सर्वः कनकः काञ्चनच्छविः नाभिर्नन्दिकरो भावः पुष्करस्थपति स्थिरः। द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः। सगणो गणकारश्च भूतवाहनसारथिः भस्माशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः। लोकपालः तथा लोको महात्मा सर्वपूजितः। शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः। आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखस्ताम्रोष्ठो ह्यम्बुजालः सुनिश्चलः। कपिलः कपिशः शुक्लः आयुश्चैव परोपरः। गन्धर्वो ह्यदितिस्तार्क्ष्यः सुविज्ञेयः सुशारदः। परश्वधायुधो देवो ह्यनुकारी सुबान्धवः। तुम्बवीणो महाक्रोधः ऊर्ध्वरेता जलेशयः। उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः। सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः। बन्धनो बन्धकर्ता च सुबन्धनविमोचनः। स यज्ञारिः स कामारिः महादंष्ट्रो महायुधः। बहुधा निन्दितः सर्वः शङ्करश्चन्द्रशेखरः। अमरेशो महादेवो विश्वदेवः सुरारिः। अहिर्बुध्न्यो नीलाभश्च चेकितानो हविस्तथा। अजैकपाच्च कापाली त्रिशङ्कुरजितः शिवः। धन्वन्तरिर्धूमकेतुः स्कन्दो वैश्रवणस्तथा। धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः। प्रभावः सर्वगो वायुः अर्यमा सविता रविः। उषङ्कुश्च विधाता च मान्धाता भूतभावनः। विभुर्वर्णविभावी च सर्वकामगुणावहः। पद्मनाभो महागर्भः चन्द्रवक्त्रो नीलो नलः। बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी। कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः। सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः। देवदेवः सुखासक्तः सदसत्सर्वरत्नवित्। कैलासगिरिवासी च हिमवद्गिरिसंश्रयः। कुलहारी कुलकर्ता बहुविद्यो बहुप्रदः। वणिजो वर्धकी वृक्षो वकुलश्चन्दनच्छदः। सारग्रीवो महाजत्रुः अलोलश्च महौषधः। सिद्धार्थकारी सिद्धार्थः छन्दो व्याकरणोत्तरः। सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः। प्रभावात्मा जगत्कालः कालो लोकहितस्तरुः। सारङ्गो नवचक्राङ्गः केतुमाली सभावनः। भूतालयो भूतपतिः अहोरात्रमनिन्दितः। वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयुतो ह्यश्वो भुजनः प्राणधारणः। धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः गोपालिर्गोपतिर्ग्रामो गोचिर्मवसनो हरिः। हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनाम् प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः। गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः। महागीतो महानृत्यो ह्यप्सरो गणसेवितः। महाकेतुः महाधातुः नैकसानुचरश्चलः आवेदनीय आदेशः सर्वगन्धसुखावहः। तोरणस्तारणो वातः परधीपतिखेचरः संयोगो वर्धनो वृद्धो ह्यतिवृद्धो गुणाधिकः। नित्यात्मसहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः। आषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो हरः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः। शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः। समाम्नायो समाम्नायः तीर्थदेवो महारथः। निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः। रत्नप्रभूतो रक्ताङ्गो महार्णवनिपानवित् मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः। आरोहणोऽधिरोहश्च शीलधारी महायशाः सेनाकल्पो महाकल्पो योगो योगकरो हरिः। युगरूपो महारूपो महानागहनो वधः। न्यायनिर्वहणः पादः पण्डितो ह्यचलोपमः। बहुमालो महामालः शशिहरसुलोचनः। विस्तारो लवणः कूपः त्रियुगः सफलोदयः। त्रिलोचनो विषण्णाङ्गो मणिविद्धो जटाधरः। बिन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सहः। निवेदनः सुखाजातः सुगन्धारो महाधनुः। गन्धपाली च भगवानुत्थानः सर्वकर्मणां मन्थानो बहुलो वायुः सकलः सर्वलोचनः। तलस्तालः करस्थाली ऊर्ध्वसंहननो महान्। छत्रं सुच्छत्रो विख्यातो लोकः सर्वाश्रयः क्रमः। मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः। हर्यक्षः ककुभो वज्री शतजिह्वः सहस्रपात्। सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः। सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत्। पवित्रं त्रिककृन्मन्त्रः कनिष्ठः कृष्णपिङ्गळः। ब्रह्मदण्डविनिर्माता शतघ्नीपाशशक्तिमान्। पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मा ब्रह्मविद्ब्राह्मणो गतिः। अनन्तरूपो नैकात्मा तिग्मतेजा स्वयंभुवः। ऊर्ध्वगात्मा पशुपतिः वातरंहा मनोजवः। चन्दनी पद्मनाळाग्रह सुरभ्युत्तरणो नरः। कर्णिकारमहास्रग्वी नीलमौळिः पिनाकधृत्। उमापतिरुमाकान्तो जाह्नवी धृदुमाधवः। वरो वरार्हो वरदो वरेण्यः सुमहास्वनः। महाप्रसादो दमनः शत्रुहा श्वेतपिङ्गलः। प्रीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत्। सर्वपार्श्वमुखस्त्र्यक्षो धर्मसाधारणो वरः। चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः। साध्यर्षिर्वसुरादित्यो विवस्वान् सवितामृतः। व्यासः सर्गः सुसंक्षेपो विस्तरः पर्ययो नरः। ऋतुः संवत्सरो मासः पक्षः संख्या समापनः। कला काष्ठालवा मात्रा मुहूर्ताः क्षपाक्षणाः। विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यः सुनिर्गमः। सदसद्व्यक्तमव्यक्तं पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। निर्वाणं ह्लादनश्चैव ब्रह्मलोकः परागतिः। देवासुरविनिर्माता देवासुरपरायणः। देवासुरगुरुर्देवो देवासुरनमस्कृतः। देवासुरमहामात्रो देवासुरगणाश्रयः। देवासुरगणाध्यक्षो देवासुरगणाग्रणीः। देवादिदेवो देवर्षिः देवासुरवरप्रदः। देवासुरेश्वरो विश्वो देवासुरमहेश्वरः। सर्वदेवमयो चिन्त्यो देवतात्मात्मसम्भवः। उद्भित्त्रिविक्रमो वैद्यो विरजो नीरजोमरः। ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः। विबुधोऽग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः। सुयुक्तशोभनो वज्री प्रासानां प्रभवो व्ययः। गुहः कान्तो निजः सर्गः पवित्रं सर्वपावनः। शृङ्गी शृङ्गप्रियो बभ्रु राजराजो निरामयः। अभिरामः सुरगणो विरामः सर्वसाधनः। ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः। स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः। सिद्धार्थः सिद्धभूतार्थो चिन्त्यः सत्यव्रतः शुचिः। व्रताधिपः परं ब्रह्म भक्तानां परमागतिः। विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत्। विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत्।